इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता आदौ मुख्य वार्ताः कृषीबलानाम् आन्दोलनमालक्ष्य उच्चस्तरीय अधिकारिणः अथ कृषकान् चान्तरा सम्प्रति राजधान्यां नवदिल्ल्यां मन्त्रणा समाचरति। जम्मूकश्मीरे जनपद विकास परिषदः द्वितीय चरणस्य 43 क्षेत्रेष् मतदानं प्रचलति। देशे कोरोनातः स्वस्थतामितिः समेध्य 94 परिमिता संजाता। साम्प्रतं यावत् 14 कोटि परीक्षणानि संवृत्तानि। केन्द्रीय मन्त्रिमण्डले सचिवः राजीवः गाबा अद्य राष्ट्रियापत् प्रबन्धन समितेः मन्त्रणायाः अध्यक्षतां समाचरत्। अपि च अद्य विश्व एड्स दिवसः परिपाल्यते। कोरोना महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विस्तरेण। कृषीबलानाम् आन्दोलनमालक्ष्य उच्चस्तरीय अधिकारिणः अथ कृषकान् चान्तरा सम्प्रति राजधान्यां नवदिल्ल्यां मन्त्रणा समाचरति। कृषकैः सह उपवेशनात् पूर्वं गृहमन्त्री अमितशाहः, कृषिमन्त्री नरेन्द्रसिंहतोमरः, रक्षामन्त्री राजनाथसिंहः, भारतीय जनतादलस्य अध्यक्षः जेपीनड्डा च उक्तसन्दर्भे मिथः विचारविनिमयं कृतवन्तः। इदानीं कृषिमन्त्री वाणिज्योद्योगमन्त्री पीयूषगोयलः अथ वाणिज्योद्योगराज्यमन्त्री सोमप्रकाशः कृषीवलानां प्रतिनिधिभिः समं संवादं समाचरन्ति। ध्येयमस्ति यत् अत्र मन्त्रणायां भूयोऽपि 32 कृषिसंघटनानां प्रतिनिधयः भागं गृह्णन्ति। जम्मूकश्मीरे जनपद विकास परिषदः द्वितीय चरणस्य 43 क्षेत्रेष् मतदानं प्रचलति। अस्मिन् 25 क्षेत्राणि कश्मीर उपत्यकायाः अथ 18 क्षेत्राणि जम्मू संभागस्य वर्तन्ते। अस्मिन् मतदानचरणे 90,000+ जनाः 21+ प्रत्याशिनां राजनीतिक भाग्यस्य निर्णयं विधास्यन्ति। उत्तरप्रदेशे अद्य विधानपरिषदः शिक्षक स्नातक निर्वाचन क्षेत्राणाम् 11 आसनानां कृते मतदानं प्रचलति। द्विवादनं यावत् राज्ये 38.29% मतदानस्य सूचना समधिगता। अपरत्र बृहत् हैदराबाद नगर निगम निर्वाचनाय अपि मतदानानि प्रचलन्ति। कोरोना संक्रमणस्य दिशानिर्देशानां दृढतया पालनपुरस्सरं तत्र मतदानानि अनुष्ठीयन्ते। चतुर्जनपदेष् 1,00,000+ मतदानकेन्द्राणि प्रतिष्ठापितानि सन्ति। सत्तारूढं तेलंगाना राष्ट्रिय समितिदलं संभागस्य सर्वेष् 150 आसनेष् तत्रैव भाजपादलं 49 आसनेष् स्पर्धते। ध्येयमस्ति यत् एतन्निर्वाचने 670 पंजीकृतानां प्रत्याशिनाम् अथ 15.4% स्वतन्त्र प्रत्याशिनां राजनीतिक भाग्य निर्णयो विधास्यते। भारतेन कोरोना संक्रमणं विरुध्य प्रवर्तिते युद्धे महत्वपूर्णाः पदक्रमाः समुत्थापिताः। परिणामस्वरूपं विषाणोः नूतनानां प्रकरणानां नियन्त्रणे सफलता अधिगता। अनुक्रमं 24 दिवसेभ्यः संक्रमणस्य अभिनव प्रकरणानि प्रतिदिनं 50,000+ न्यूनानि पुष्टिंगतानि। विगते अहोरात्रे प्रायः 31,000+ कोरोना प्रकरणानि समंकितानि। यद्यपि समानसमये एव 80+ संक्रमणग्रस्ताः दिवंगताः। अत्रान्तरे 42,000+ रोगपीडिताः चिकित्सावकाशं प्राप्ताः। एतदतिरिच्य अद्यावधि देशे प्रायेण 90,000+88,00,000 संख्याकाः जनाः महामार्या संक्रमिताः संवृत्ताः। स्वस्थतामितिश्चापि समेध्य 94 परिमिता संजाता।
इत्थं भारते संक्रमणग्रस्तानां अपेक्षया स्वस्थीभूतानां संख्या विंशगुणिता वर्तते। ध्येयमस्ति यत् वर्तमाने अधिदेशं संक्रमिता केवलं 6,35,000+4,00,000 एव जना अवशिष्टा। स्वास्थ्य मन्त्रालयानुसारि शिष्टेषु नवरोगिषु 78 मितानि नवप्रकरणानि दिल्ली, महाराष्ट्र, केरल, पश्चिमबंगाल, हरियाणा, राजस्थान प्रभृतिषु राज्येषु एव अंकितानि सन्ति। गतासु 24 होरासु कोरोणा महामार्या 77,09,00,000 प्रारूप परीक्षणानि विहितानि। इत्थम् इदानीं यावत् आहत्य भारते 50,00,013,14,00,000 संख्याकानि कोरोणा परीक्षणानि सञ्जातानि। सम्प्रति वार्ताः भवन्तः आकाशवाणीतः श्रण्वन्ति। केन्द्रीय मन्त्रिमण्डले सचिवः राजीवः गाबा अद्य राष्ट्रियापत् प्रबन्धक समितेः मन्त्रणायाः अध्यक्षतां समाचरत्। दृश्यश्रव्यप्रणाल्या असौ अत्रोपवेशने सहभागम् आवहत्। तमिलनाडु केरल राज्ययोः दक्षिणवर्तिषु तटीय क्षेत्रेषु प्रवर्तमानां चक्रवातस्थितिं समीक्षितुं श्रीगाबावर्येण मन्त्रणेयम् आचरिता। अत्रोपवेशने तमिलनाडु केरल राज्ययोः सचिव प्रमुखौ लक्षद्वीपस्य परामर्शदः अपि च विभिन्नानां मन्त्रालयानां सचिवाः समुपस्थिताः अवर्तन्त। अत्रान्तरे काचिदपि अवांछित स्थितिं सम्मुखीकरण पराः स्वीय सज्जताः विभागैः सम्प्रस्तुताः। अद्य भारतीय सीमा सुरक्षा बलं स्वीयं 650वां स्थापना दिवसं परिपालयति। इदं हि भारतस्य प्रथमं सीमा सुरक्षा बलं वर्तते। गतशताब्दस्य 65वें वर्षे भारत पाकिस्तानयोर्मध्ये संजातस्य युद्धस्य सद्योनन्तरं भारतीय संसदा उक्त बल सम्बद्ध अनुच्छेद दिसम्बर मासस्य आदिमे दिनांके पारित आसीत्। दिवसोपलक्ष्ये अद्य नवदेहल्या सीमा सुरक्षा बलस्य परिसरे आयोजिते कार्यक्रमे उक्तबल निदेशक राकेश अस्थाना राष्ट्रं समाश्वासयत् यत् राष्ट्र सुरक्षायै सीमा सुरक्षा बलं सुदृढं समाचरति। अपि च पाकिस्तानेन विधीयमाना अवैध प्रवेश प्रयासा बलेन दृढतया विफलीक्रियते। अद्य विश्व एड्स दिवस अस्ति। एतत् संक्रमण रोगं प्रति जनजागरूकता विस्तारम् उद्दिश्य दिनमिदं मान्यते। ऐक्यभावनया एचआईवी त्याख्यस्य रोगस्य उन्मूलनाय अथ एतद्रोगेण दुष्पीडितानां साहाय्यार्थं जनान् प्रेरयति अयं दिवस। विश्व स्वास्थ्य संघटनानुगुणं गतवर्षे सम्पूर्णेऽपि विश्वे 80,00,000+3,00,000 मानवा उक्तरोगेण आक्रान्ता आसन्। अवधेयमस्ति यत् भारतेन प्रथमं तावत् गतशताब्दस्य 92वें वर्षे राष्ट्रिय एड्स नियन्त्रण कार्यक्रमस्य समारम्भ कृत आसीत्। अनन्तरं देशेन एतत् संक्रमणं विरुध्य जनजागरणाय अथ एतन्निरोधाय महत्वपूर्णा पदक्षेपा समुत्थापिता आसन्। आकाशवाण्या सह साधिते विशिष्ट साक्षात्कारे भारते कार्यलग्नेन संयुक्तराष्ट्रस्य एड्स निदेशकेन बिलाल कामरा इत्यनेन एड्स रोगस्य नियन्त्रणाय भारतस्य भूमिका प्रशंसिता। अभिनेत्री उर्मिला मातोंडकर कतिपय वर्ष पूर्व कांग्रेस दलात् त्यागपत्रं प्रदत्तवती। अद्य इयं शिवसेना दलं प्रविष्टवती। अत्रावसरे महाराष्ट्रस्य मुख्यमन्त्रिणः मुख्यमन्त्री उद्धव ठाकरे अपि समुपस्थितः अवर्तत। अभिनेत्र्याः प्रवेशम् आलक्ष्य राज्यस्य पर्यटनमन्त्री आदित्य ठाकरे ट्वीट सन्देशं प्राकाशयत्, तस्याः स्वागतं च व्याहरत्। इदानीं मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। कृषीवलानां आन्दोलनमालक्ष्य उच्चस्तरीय अधिकारिणः अथ कृषकाञ्चान्तरा सम्प्रति राजधान्यां नवदिल्ल्यां मन्त्रणा समाचरति। जम्मूकश्मीरे जनपद विकास परिषदः द्वितीयचरणस्य 43 क्षेत्रेष् मतदानं प्रचलति। देशे कोरोनातः स्वस्थतामितिः समेध्य 94 परिमिता सञ्जाता। साम्प्रतं यावत् 14,00,000 परीक्षणानि संवृत्तानि। इति वार्ताः।